श्रीमन्नारायणीयम् अथ नवमस्कन्दः पञ्चत्रिंशत् दशकम् श्रीमद् रामायणम् सुग्रीवसख्यात् प्रवृत्तिः नीतसुग्रीव तदनु हनुमता यं चैः छित्त्वां पुष्टे भूयो लुलुविदयुगपत् पत्रिणा सप्तशालान् हत्वा सुग्रीवघातोद्यतमतुलबलम् वालिनं व्याजवृत्या वर्षा लित त्वं मतङ्गाश्रमा ते सुग्रीवेणानुजोत्या सभयमभीयता योहितां वाहिनी ताम् संदेशञ्चाङ्गुलीयम् पवनसुखकरे राधिशो मोदशाली मार्गे मार्गे ममागे कपि विलविकरा त्वत्प्रिया तप्रयासैः तद्वार्ता कर्णनोद्यद्गरुदुरुझव पाति तं पाति वाक्य प्रोत्तीर्णानोदिरन्तनकदा दीक्षाङ्गुलीयम् प्रक्षुत्योद्यानमक्ष क्षपणक्षणरण ध्यानमक्ष दृष्ट्वा प्लुष्ट्वा थलम् हनुमान् मौलिरत्नन्दति त्वं सुग्रीवाङ्गदादि प्रबलकपि च मो चक्रधिक्रान्तभूमि चक्रोविक्रम्यपारे जनदिनिशुचरेन्द्रोनुजा श्रीयमाणः शत्रोक्तां शत्रुवार्ताम् रहसि निशमयन् प्रार्थनापार्थ्यरोष प्रास्ताग्नेयाश्रतेजिगिरा लब्धवान् मध्यमार्गम् शैराशान्तरोपा उतगिरिनिकरै सेतुमाधाप्य ज्ञातो यातु न्यामध्यदंश्रा नखशिखरिशिला चालसस्त्रै स्वसैन्यै व्याकुर्वन् सानुजस्त्वं समरभुवि परम् विक्रमं शक्रचित्रा वेगान्नावात्रबद्ध पतपतिगरुन् मारुतै मोचितो भूः स्वत्रशक्ति शक्ति वातजानीतशैल ग्राणात्रा घिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भना कुम्भकर्णं सम्प्राप्तं कम्पितोर्वितलम् अखिलचमो भक्षिणो द्यक्षिणोऽस्त्वम् सुह्नाञ भारि सम्पेशित रथकवचो रावणेनाभियुज्यन् ब्रह्मास्त्रेणाद्य बिन्दन् गणततिमबलाम् अग्निशुद्धां प्रगृह्णन् देवश्रेणीवरो जीवित समरमृतैः रक्षितैरुक्षसङ्गैः लङ्काम् भद्रा च साकं निजनगरमगा सप्रिय पुष्पकेन प्रीतो दिव्याभिषेकैर् अयुतसमधिकार वत्सरां पर्यरंसीः मैथिल्यां पाप वा शिव शिव किलता गद्विनीमभ्य आसी शत्रुग्ने नाथयित्वा लवणनिसिचरन् प्रार्थय शूसपाशम् तावद्वाणि कितसिता सुतौ ते वाल्मीकि स्वत्सुतोद्गापितमधुरकृते राज्ञियायज्ञवाटे सीतां त्वय्याप्तु खामे क्षितिमविशदशो पञ्चकालार्थ भूः एतो मग्ननिःशेषवृत्यै सा कन्नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाह्यम् सोऽयं मद्यावतार सवकलु नियतम् मद्यशिक्षार्थमेवम् विश्लेषार्तिर्निरागस्य जनमपि भवेत् कामधर्मातिसत्य नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रिया नो चेत् स्वात्मानुभू विक्रिया कोदण्डपाणि नो चे स्वात्मानुभूते क्वनु तव मनसो विक्रिया कोदण्डपाणि सत्त्वं सत्वैकमूर्ते पवनपुरपते व्याधुनु व्याधिता पान् सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्यादुनो व्याधितापान् श्रीरङ्गे नमः जानकीकां राम राम सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गो